इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सुरेश चंद शर्मा आदौ मुख्य वार्ताः प्रधानमंत्री श्री नरेन्द्र मोदी ऑस्ट्रेलिया देशीयः प्रधानमंत्री स्कॉट मॉरिसनः च अद्य आभासीय माध्यमेन शिखर सम्मेलने भागं गृहीष्यतः कार्मिक भविष्य निधि संगठनेन प्रवर्तमान वर्षे जनवरी मासे 31,000+15,00,000 संख्याकाः नवाः सदस्याः संयोजिताः प्रधानमन्त्रिणा नरेन्द्र मोदिना आत्मनिर्भर भारतस्य संकल्पनां संवर्धयितुं स्वदेशीयोत्पादानां प्रयोगाय जनाः समाहूताः अपि च राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 21,80,00,000+ कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रम् ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्रीनरेन्द्रमोदी ऑस्ट्रेलिया देशीयः प्रधानमन्त्री स्कॉट मॉरिसनः च अद्य आभासीय माध्यमेन शिखर सम्मेलने भागं गृहीष्यतः। विदेशमन्त्रालयेन विज्ञापितं यत् शिखर सम्मेलनमेतत् प्रथमं आभासीयं शिखर सम्मेलनम् अनुसरति यच्च 20-20,000 वर्षे समायोजितमासीत्, यत्र भारत ऑस्ट्रेलिययोः मध्ये द्विपक्षीयाः सम्बन्धाः व्यापक रणनीतिक सहभागित्वे संवर्धिताः आसन्। एतत् शिखर सम्मेलनान्तर्गतं उभौ नेतारौ व्यापक रणनीतिक सहभागित्वस्य विभिन्नानां पदक्षेपानां आकलनं करिष्यतः। शिखर सम्मेलनमेतत् उभयोः देशयोः मध्ये विविध क्षेत्रेषु संवर्धित सहयोगस्य मार्गं प्रशस्तं करिष्यति। एतस्मिन् शिखर सम्मेलने विज्ञानं, प्रविधिं, रक्षां, रणनीतिक सहयोगं, जलसंसाधन प्रबन्धनं, लोकप्रशासनं समेत्य नैकेषु विषयेषु व्यापक चर्चा भविष्यति। कार्मिक भविष्यनिधि संघटनेन प्रवर्तमान वर्षे जनवरी मासे 31,000+15,00,000 संख्याकाः नवाः सदस्याः संयोजिताः। भविष्यनिधि संघटनेन संसूचितं यत् तुलनात्मक गणनेनापि जनवरी मासे नवसंयोजितानां वृद्धिः संसूच्यते। कार्मिक भविष्यनिधिः एवं विविध प्रावधान अधिनियमस्य सामाजिक सुरक्षान्तर्गतं प्रथमं वारं प्रायशः 8,50,000 संख्याकाः नवाः सदस्याः पंजीकृताः सन्ति। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना आत्मनिर्भर भारतस्य संकल्पनां संवर्धयितुं स्वदेशीयोत्पादानां प्रयोगाय जनाः समाहूताः। प्रधानमन्त्री श्रीनरेन्द्रमोदी अहमदाबादे स्वामी नारायण गुरुकुल विश्वविद्या प्रतिष्ठानम् इत्येतस्य कार्यक्रमं सम्बोधयन् गतदिने एताः विचारान् प्रकटितवान्। आभासीय माध्यमेन कार्यक्रमेऽस्मिन् श्री धर्म जीवन गाथा इत्येतस्य पुस्तकस्य 6-खण्डयुतं संस्करणमपि श्री मोदी प्रसारितवान्। प्रधानमन्त्री श्री नरेन्द्र मोदी प्रोक्तवान् यत् देशः क्रीडकस्य लक्ष्यसेनस्य अभूतपूर्व उपलब्धौ गौरवान्वितो वर्तते। स्वीय ट्वीट माध्यमेन श्री मोदी समुदीरितवान् यत् लक्ष्यसेनः उत्कृष्टं धैर्य प्रदर्शनं च प्रदर्शितवान्, अभूतपूर्व क्रीडा प्रदर्शनं च विहितवान्। प्रधानमन्त्री तस्मै आगामि क्रीडाभ्यः शुभकामनाः दत्तवान्, विश्वासं च प्रकटितवान् यत् लक्ष्यसेनः सफलतायाः चरमोत्कर्षं प्राप्स्यति। अपि च राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 21,80,00,000+ कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। इति वार्ताः।